पुत्रासो जत्रापितारो भवन्ति मानो मध्यारिगीतायुर्गन्तो आदित्यरादितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विषवे देवाय देते पंचजना आदित्यजातमादित्यजानितवम् यौहौसां चिरन्तरिक्षगुगादे पृथ्वी शान्तिरापः शान्तिरोगधयः शान्तिः वनस्पतयः शान्तिर्विषवे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्ति सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयान्नः पशुभ्यः तो कैमरा में शान्तिर्भवतो श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः सचेपुरन्द्राभ्यां नमः श्रीमाता पितृषणकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः वास्तुदेवताभ्यो नमः अस्तान्देवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः एतत् कर्म प्रधान देवताभ्यो नमः सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः ॐ सुमुखशेखदन्तश्च कपिलो गजकाळकः लम्बोदरस्य विकटो भिन्ननासो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि य पठेत् शृणुयादवेत् विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटश्चैव